श्रीमन्नारायणीयम् अतः द्वितीयस्कन्दः सप्तमं दशकम् ब्रह्मणस्तपवैकुण्ठदर्शनञ्च हिरण्यगर्भोत्पत्तिः एवं देवचतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये सिधाता धातास्वयं यं शंशन्ति त्रैलोक्य जीवात्मकम् यो भूत्स्पीतरजोविकारविकसन् नानासि सृक्षारसः सोऽयं विश्वविसर्गदत्तहृदय सम्पश्यमानस्वयं बोधं कल्पनवाप्य विश्वविषयन् चिन्ताकुलस्तस्ति वा तावत्त्वं जगतां पदे तपतपेत्येवं हि वह्यसी वाणी मे कुर्वं तपःप्रेरणां कोऽसौ मामवदत् पुमानिति जला पूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य नीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमात्रतपसा तेन त्वमाराधितः तस्मै दर्शितवान् सैश्वनिलयं माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं सान्द्रानन्दजरी च यत्र परमज्योतिःप्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमणि श्यामावदातद्विशो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथाविधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धामनिरस्त शमलं वैकुण्ठरूपञ्जयेत् नाना दिव्यमधूजनैरभिमृता विद्युल्लतातुल्यया विश्वोन्मादनहृत्यगात्र लतया विद्योतिताशान्तरा त्वत्पादाम्बुजसौरभैकुतुकाल् लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यमिभवान् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शयते निजपदे रत्नासनाध्यासितं भास्वकोटिलसत्किरीटकटकाद् आकल्पदी प्राकृती छायारुणंकारणं विश्वेशांतवरूपमैक्षत कारणं विश्वे विधिस्तत्ते विभो भातु मे कालाम्बोधकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वान् मुदारमन्दहसित स्यन्दप्रसन्नाननं राजकम्बुगदारिपङ्कज धर श्रीमत्पुजामण्डलम् स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संभृतसम्भ्रमकमलभूत्वत्पादपाथोरुहे हर्षावेशवसंवदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा तदापादय द्वैताद्वैतभवत्स्वरूप परमित्या च तन् त्वाम् भजे आताम्रे चरणे विनम्रमततं हस्ते न हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि स जायते इत्याभाष्यगिरं प्रतोष्य नितराम् तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयस्य भगवन् श्रीहरिये नमः सर्वत्र गोविन्द, गोविन्दनामसङ्कीर्तनं गोविन्दा, गोविन्दा